नमस्कृताभीष्टवर प्रदाभ्याम् नारायणेनार्चित पादुकाभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम् रसवाहनाभ्याम् विरंचि विष्णुमन्त्र सुपूजिताभ्याम् विभूति पाटी रविलेपनाभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम् जगदीश्वराभ्याम् जगत्पतिभ्याम् जय विग्रहाभ्याम् जम्भारमुखे रविवन्दिताभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम् परमो सदाभ्याम् पंचाचरी पंचररञ्जिताभ्याम् प्रपंच सृष्टि स्थिति संग्रतेभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम् मतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम् भुजाभ्याम् अशेषलोके कहितङ्कराभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम् कलिनाशनाभ्याम् कङ्कालकल्याणभवोदराभ्याम् कैलासशैलस्थितदेवताभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम् मसुभापाभ्याम् अशेषलोके कहिशङ्कराभ्याम् अकुण्ठिताभ्याम् स्मृतिसंमृताभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम् रथवाहनाभ्याम् रवीन्द्रवैश्वानरलोचनाभ्याम् राकाशशान्तासमुखाम्बुजाभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम् जटिलन्धराभ्याम् जरामृतिभ्याम् च विवर्जिताभ्याम् जनार्दनाभ्योद्भवपूजिताभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम् विषमेक्षणाभ्याम् बिल्वक्षदामल्लिकताम्रतभ्याम् शोभावती शान्तवती स्वराभ्याम् नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्याम् पशुपालकाभ्याम् जगत्त्रयीरक्षणवर्धनाभ्याम् समस्तदेवा सुरपूजिताभ्याम् नमो नमः शंकर पार्वतीभ्याम् स्तोत्रं त्रिसंध्यं शिवपार्वतीयं भक्त्या पटे द्वादशकं नरो यः सर्वसौभाग्यफलानि भुङ्क्ते शतायुरन्ते शिवलोकमेति शतायुरन्ते शिवलोकमेति।
शिवाय, ओम नमः शिवाय, ओम नमः शिवाय, ओम नमः शिवाय।